कक्षायाः आरम्भं वयं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सर्वेषाम् आगतानां स्वागतं करोमि। सम्प्रति महाकवेः कालिदासस्य रघुवंशमहाकाव्यस्य अध्ययनम् अस्माभिः क्रियमाणमस्ति। एतावत् पर्यन्तं 29 श्लोकानाम् अध्ययनम् अस्माभिः समाप्तम्। गतकक्षायां वयं श्लोकद्वयम् अधीतवन्तः। ते श्लोकाः भवन्तः सर्वे जानीयुः वा शेर् करोमि? नमस्ते महोदय। नमस्ते महोदय। नमस्ते नमस्ते, भवान् स्वागतं कृष्णप्रिय। अहं सम्यक् एव भवामि, धन्यवादः। किञ्चित् शेर् करोतु महोदय। निश्चयेन करोमि, चिन्ता मास्तु। नमस्ते महोदय, नमो नमः। नमो नमः। सर्वे द्रष्टुं शक्नुवन्ति वा? आम् महोदय। आं महोदय। नमस्ते। नमस्ते, स्वागतं। प्रभातं। सुप्रभातं, स्वागतं भगिनि। 29 श्लोकः तथा 28 श्लोकानाम् अध्ययनम् अस्माभिः समाप्तम्। द्वेषोऽपि सम्मतस्सिष्टस्तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियोऽप्यासीदङ्गुलीवोरगक्षता। दिलीपस्य विषये कविः वदति, सः कीदृशः आसीत्। तस्मिन् रागद्वेषः न आसीताम्। तस्य कृते ये सर्वे जनानां कृते शिष्ट व्यवहारं कुर्वन्ति, ये सर्वे शुभकार्यम् एव करोति, सर्वदा सर्वेषां हितम् एव चिन्तयति, ते जनाः एव दिलीपस्य मित्राणि भवन्ति अथवा मित्रैव भवन्ति। परन्तु यदा कोऽपि प्रियः आसीत्, परन्तु ते दौष्ट्यम् आचरति, तथा स किं करोति, यथा कविः बहु उत्तमा एकाम् उपमां ददाति। अंगुली इव उर्गक्षता अंगुली इव। यदा अस्माकम् अंगुल्यां सर्पः दशति, यदा अस्माकम् अंगुली सर्पदृष्टा भवति, तर्हि वयं किं कर्तुं शक्नुमः? यतोहि अस्माकं प्रिया अंगुलीमस्ति, तथापि अस्माभिः तस्य छेदनं करणीयम्। अन्यथा सर्वेषु अंगेषु संपूर्ण अंगे अथवा संपूर्ण हस्ते विषं भवति। तेन कारणेन तस्य त्यागः अपि करणीयम्। तादृशमेव दिलीपः अपि करोति। अंगुली इव उर्गक्षता अंगुली इव। यथा अस्माभिः तस्य त्याग करणीयः, तादृशमेव यत् कोऽपि जनः प्रियः अस्ति परन्तु दुष्टव्यवहारं करोति, तस्य
दिलीपः त्यागं करोति इति कविः वदति। सर्वान् जनान् समत्वभावेन समत्वदृष्ट्या पश्यति स्म। अयं मम जनः अति तं स्निह्यामि। अयं दुष्टजनः न, परन्तु मम प्रियजनः नास्ति। शत्रु स्यात्, परन्तु सः इष्टः जनः। तथापि हम द्वेष्मि इति तस्य मनसि विचारः न आगच्छति। दिलीप के मन में कैसे भाव थे, कवि यहाँ पर उसकी कल्पना की है। दिलीप के मन में कोई राग और द्वेष नहीं था किसी के भी प्रति। जो दूसरों जनों के लिए, दूसरे आदमियों के लिए अच्छा सोचता था, वो ही दिलीप को प्रिय था। और जो अपना व्यक्ति होकर भी दूसरों के प्रति कुछ दुष्ट आचरण करता था, तो वो उसके लिए अप्रिय था और वो उसका वैसे ही त्याग करता था जैसे अंगुली उर्गक्षता इव। हमारी अंगुली में यदि सर्पदंश हो जाता है तो हम लोग उसको काट देते हैं। जैसे करके हम लोग को सर्व अंग में या हाथ में पूरा विष फैल नहीं जाता, इसी कारण से हम लोग उसको काट के अलग कर देते हैं। वैसे ही दिलीप भी यही करता था कि अपना प्रिय हो है, लेकिन वो दुष्ट कार्य करता है, सबको बहुत तर्जनम करता है, या उसको सभी को अच्छा नहीं करता, सबके साथ में व्यवहार नहीं करता। यथा हम संस्कृते वदामि चेत् दौष्ट्यम आचरति, ते तान् जनान् सः त्यजति इति कविः वदति। अयं श्लोकः सर्वे ज्ञातुं शक्नुवन्ति वा? अस्मिन् श्लोके कापि शङ्का अस्ति चेत् पृच्छन्तु। पुनः 29तमः श्लोकः। दिलीपे सद्गुणाः सन्ति। एतावत् पर्यन्तं कविः गुणान् एव वर्णयति। दिलीपे कति गुणाः सन्ति, तस्य राज्यशासनं कथमासीत्, प्रजावात्सल्यं कथमासीत्, एतादृशान् गुणान् सः वर्णयति। तर्हि तस्य मनसि एकः भावः अपि आयाति। निश्चयेन दिलीपं साक्षात् ब्रह्मणः सृष्टः इति वदति। जैसे साक्षात ब्रह्मा ने दिलीप का सर्जन किया है, ऐसे ही कवि की ये कल्पना है यहाँ पर। जैसे पंच महाभूतों से हम लोग सभी का सर्जन होता है, अग्नि, वायु, आकाश, भूमि और जल। शायद इसी से ही दिलीप का भी सर्जन हुआ है। लेकिन उसमें और हम में फर्क क्या है? उसके सभी गुण हैं, वो सभी परार्थेक फलाह, सब दूसरों के लिए होते थे, अपने लिए कुछ भी नहीं। उसने शादी भी की तो संतान के लिए की, क्योंकि मेरा राज्य आगे बढ़े, अपने लिए नहीं, अपने काम सुख के लिए नहीं, क्योंकि केवल उसी के लिए जो संसार, उसका राज्य के लिए, प्रजा का जैसे कल्याण हो। सभी को उसके राज्य में पढ़ना, जब बच्चा होता है तब तक माँ बाप की जिम्मेदारी है, उसके बाद सभी जिम्मेदारी राजा वहन करता था अथवा राज्य वहन करता था। उसका पढ़ाना, खाना खिलाना, उसकी नौकरी, जीवन निर्वाह कैसे चले, वो सभी एक पिता की तरह वो निभाता था। तो ऐसे सब सद्गुण देख करके कवि की एक कल्पना होती है कि शायद इसमें खुद ब्रह्मा ने निर्माण किया है, क्योंकि इसमें कोई अवगुण तो दिखते ही नहीं है मुझे। इसमें सभी जो गुण हैं वो सभी परार्थिक फलाह, सभी परार्थ के सभी दूसरों के उपकार के लिए ही है सब। जैसे पंच महाभूत समाधि हम लोग बोलते हैं कि पंच महाभूत हैं, वो अपने लिए कुछ करते हैं क्या? आकाश अपने लिए कुछ नहीं करता,
जन्मभूमि अपने लिए कुछ नहीं करती, क्षमा करती है सबको। इतना वेट है, इतना मतलब भार सहन करती है, इतना दूसरों के साथ उसमें दुर्व्यवहार करते हैं, फिर भी हमेशा क्षमाशील स्वभाव है पृथ्वी का। जल वो अपने लिए नहीं बहता, हमेशा दूसरों के लिए, कि भाई मेरे यदि कारण किसी की उदर पूर्ति हो रही है, या किसी की तृषा शांत हो रही है, या कहीं पर भी जा करके धन धान्य आदि, पुष्प वृक्ष आदि का वर्धन हो रहा है, तो मैं उसे करूं, अपने लिए नहीं करता कुछ भी। जल वायु भी दूसरे के लिए करता है, हमेशा बहते रहता है, क्योंकि दूसरों में वो प्राण का संचारण कर सके। सभी के लिए हमेशा ये पंच महाभूत हमेशा दूसरों के भलाई के लिए काम करते हैं। ऐसे ही शायद ब्रह्मा ने खुद ये पंच महाभूतों से भी जो अच्छे गुण हैं वो लेकर के शायद दिलीप का सर्जन किया है, इसलिए उसमें कोई अवगुण आ ही नहीं सकते। इसीलिए तथा ही सर्वे तस्यासन परार्थैक फलागुणाः तस्याः सर्वे गुणाः परेषां कृते एव आसन इति अर्थः। एतान् श्लोक द्विन् श्लोकान् अस्माभिः पठितान्। इदानीं वयं 30तमः श्लोकः वयं पठामः। इदानीं दिलीपस्य राज्यविषये कविः वदति। अहम् एकवारं श्लोकं पठामि, कृपया कोऽपि अनुवदतु। द्वित्रिवारं यदा वयम् अनुवदामः तर्हि श्लोकस्य अर्थ अवगमनाय किञ्चित् क्लेशः न भवति, सरल भवति। मनोरमा भगिनी। अनुवदामि वा महोदय? आम् आम्। सवेलावप्रवलयां वदतु। सवेलावप्रवलयां एकमेकं कृत्वा आदौ इदानीं मनोरमा भगिनी वदति, सर्वे म्यूट् भवेयुः, अनन्तरं पुनः एकवारम् अहम् आह्वयामि। भवन्तः सर्वे वक्तुं शक्नुयुः, परन्तु इदानीं न। सवेलावप्रवलयां वदतु। सवेलावप्रवलयां परीक्षी सवेलावप्रवलयां परीक्षीकृतसागरां परिखीकृतसागरां परिखीकृतसागरां सवेलावप्रवलयां परीक्षीकृतसागरां सवेलावप्रवलयां परिखीकृतसागरां सवेलावप्रवलयां परिखीकृतसागराम् अनन्यशासनामूर्वीम् अनन्यशासनामुर्वीम् अनन्यशासनामुर्वीम् शशासैकपुरीमिव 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 अनन्यशासनामूर्वीं शशासैकपुरीमिव अनन्यशासनामुर्वीम् शशासैकपुरीमिवीम् अनन्यशासनामुर्वीम् शशासैकपुरीमिव। सम्पूर्णं श्लोकं पठतु इदानीं। सवेलावप्रवलयां परिखीकृतसागराम् अनन्यशासनामुर्वीम् शशासैकपुरीमिव। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति? अहं वदामि वा? अहं वदामि। हस्तं नयतु कृपया। भुवनेश्वरी भगिनी वा अन्नपूर्णा भगिनी का वक्तुम् इच्छति? भुवनेश्वरी अस्तु, भुवनेश्वरी जी वदतु कृपया। सवेलावप्रवलयां सवेलावप्रवलयां द्विवारं सवेलावप्रवलयां परिखीकृतसागरां परिकीकृतसागरां परिकीकृतसागरां सवेलावप्रवलयां परिखीकृतसागरां सवेलावप्रवलयां परिकीकृतसागरां सवेलावप्रवलयां
परिकीकृतसागराम् अनन्यशासनामूर्वीम् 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 शशासैकपुरीमिव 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 अनन्यशासनामूर्वीम् शशासैकपुरीमिव अनन्यशासनामूर्वीम् शशासैकपुरीमिव सम्पूर्णं श्लोकं वदतु इदानीं। स वेलावप्रवलयाम् परिकीकृतसागराम् अनन्यशासनामूर्वीम् शशासैकपुरीमिव। उत्तमं, धन्यवादः भगिनी। धन्यवादः। आशुतोष महोदय, भवान् वक्तुम् इच्छति वा? आम् महोदय, वदतु। सवेलावप्रवलयां परिखीकृतसागराम् अनन्यशासनामुर्वीं शशासैकपुरीमिव। उत्तमम्। अन्य कोऽपि? अहं वदामि वा महोदय? शङ्कर महोदय, भवान् वदतु। स वेलावप्रलवय वप्रवलयाम् स वेलावप्रवलयां पश्यतु। स वेलावप्रवलयाम् स वेलावप्रवलयां परिकीकृतसागराम् अनन्यशासनामूर्वीं शशासैकपुरीमिव। उत्तमं, धन्यवादः। धन्यवादः। इदानीं पदच्छेदः पश्यामः। सः वेलावप्रवलयां परिखीकृतसागराम् अनन्यशासनां पूर्वीं शशास एकपुरीम् इव। एकपुरीम् इव इति पदच्छेदः। अस्तु, सः वेलावप्रवलयां परिखीकृतसागराम् अनन्यशासनां पूर्वीं शशास एकपुरीम् इव। अस्तु, इदानीं तस्य द्वित्राणि पदानि एव किञ्चित् क्लिष्टानि सन्ति, अन्ये पदानि किञ्चित् सरलानि सन्ति। आदौ वयं सरलानि पदानि पश्यामः। सः इत्युक्ते दिलीपः शशास शासनं कृतवान्। शशास शासनं कृतवान्। कां शासनं कृतवान्? ऊर्वीम्। ऊर्वीम् इत्युक्ते पृथिवीं, धरां, वसुधा, धरिणीं। शशास कीदृशं शशास? एकपुरीमिव शशास। एकपुरीम् इत्युक्ते एकनगरम् इव शशास। He ruled the entire kingdom just like it was a single city. Okay, एतावत् पर्यन्तं न कोऽपि क्लेशः? सः इत्युक्ते दिलीपः उर्वीम् एकपुरीम् इव शशास। एतावत् पर्यन्तं श्लोकस्य अर्थः। इदानीं त्रीणि पदानि कविः विशेषणरूपेण प्रयुक्तवान्। वेलावप्रवलयाम् उर्वीं परिखीकृतसागराम् उर्वीम् अनन्यशासनाम् उर्वीम्। कीदृशीम् उर्वीम् त्रिवारम्। उर्वीम् इत्युक्ते तस्य विशेषणानि सन्ति, तस्याः विशेषणानि। वेलावप्रवलयाम्, वेला इत्युक्ते सागरतटः। वप्रम् इत्युक्ते भित्तिः, मृत्तिकायाः भित्तिः, वाल्। वलयम् इत्युक्ते ब्रेस्लेट, और इफ यू कैन से वेस्ट, can you help me? There some ladies, please help me. कंगन। कंगन नहीं, जो कमर के ऊपर में जो बांधते हैं, इसको क्या बोलते हैं? कमर के ऊपर में आप कमरधनी। हाँ, वो आप वो समझ लीजिए। करधनी या तगड़ी। हाँ, हम लोग गुजराती में कंदोरा बोलते हैं इसको, सेम। तो वेलावप्रवलयाम
वेला तस्य कीदृशी तस्य शासनं राज्यमासीत्। वेला तटानि एव वप्र इत्युक्ते तस्य मृत्तिकायाः भित्तिः, लाइक अ वॉल। सो समुद्रतटाः एव तस्य राज्यस्य वॉल भवति इति। वलय इत्युक्ते लाइक इन अ सर्क्युलर शेप, बिकॉज द पृथ्वी इज राउंड। सो द कवि कल्पयति तस्य राज्यः कथं रक्षितवान् सः। It was an automatic choice. His kingdom was surrounded from all sides by oceans. So the beaches or the samudra tataha were acting as a bhitti or a wall for his kingdom, to save his kingdom. Just imagine, you must have visited the fort in Jodhpur or Jaisalmer or Hampi. Just imagine the entire kingdom, संपूर्ण राज्यम एव दुर्गे स्थितः अस्ति। राजा राज्ञः प्रसादः अपि, जनाः अपि तस्मिन्नेव निवसन्ति, आपणानि सन्ति, जलाशयाः अपि तस्मिन्नेव सन्ति। सर्वतः राज्यस्य सर्वतः भित्तिका दुर्गम एक भित्तिः भवति खलु। तस्मिन् समये मृत्तिकायाः भवेत् अथवा शिलाखण्डानि एव भवन्ति। तस्य बहिः एव जलखातः भवति, ट्रेंच। So immediately after the wall of the Durga, there is a trench, jalakhatah, encircling the complete Durga, so making it difficult to cross over. So after the sunset, so the whatever the setuhu or whatever was kept over the khatah, it was taken over at night or at the time of the fight or the battle, so that Kshatravaha आक्रमणं न कर्तुं शक्नुवन्ति, दुर्गं प्रति न गन्तुं शक्नुवन्ति। यतोहि खातः मध्ये जलजन्तवाः मकराः सन्ति, न कोऽपि तरणमपि कर्तुं शक्नुवन्ति। अतः इदानीं चिन्तयतु दिलीपस्य राज्यं कथमासीत्। समग्राः पृथिव्याः एव रक्षणं सः करोति, समुद्रतटानि एव भित्तिकारूपेण तस्य राज्यस्य रक्षणं करोति। इदानीं सागराः एव खातः इति यदा खननं कृतं तस्य परितः एव विद्यमानाः सन्ति। सामान्यरूपेण परिखाः सागराः इति न खाताः, so they are not dug up by anyone. But कवेः कल्पनां पश्यतु, समग्राः समुद्राः एव खाताः इति परिखारूपेण तस्य राज्यस्य रक्षणं करोति। अत्र परिखीकृत इति एतस्मिन् पदे कोऽपि समासः जानाति वा? समासविषये गतिसमासः। गतिसमासः ची प्रत्ययः अपरिखं परिखं कृत्वा, so which is not dug up as is dug up. So parikha इत्युक्ते digging up, the trench, okay, the trench, खननं। so khananam, generally the trench are all dug up from all sides, but here although the sagaras are not dug up, but the kavi kalpayati, yet it so happens that the samudras are acting as a trench around his kingdom, as if they were specifically dug up for that purpose. So aparikham parikham kritya, so tatra chvi pratyayana saha gati samasah bhavati. Now vela vapravalayam parikhikrita sagaram. So we have covered two aspects. One, at the whole, the samudra tataha were acting as a wall towards the encircling the entire kingdom from all sides. Now the sagaras
or the oceans were acting as a khata, trenches, just to protect this kingdom. Now, third Visheshanam, Ananya Shasanam Urvim. Ananya, na anya. Naya tatpurusha samasah, na anya. Anya kopi shasakah api nasi पृथिव्याः दिलीपसदृशः अन्य कोऽपि शासकः अपि नासीत् तादृशीम् उर्वीं सः सशास इति वक्तुम् इच्छति. सो कीदृशीम् उर्वीं दिलीपः सशास? वेलावप्रवलयाम् उर्वीं सशास, परीखीकृतसागराम् उर्वीं सशास, अनन्यशासनाम् उर्वीं सशास. So there are three adjectives he used for the earth. What type of Prithvi or what type of kingdom or dhara he was controlling? Vela Vapravalayam. Though the Sagar coast itself is acting as a wall. Parikhikruta Sagaram. Sagara itself is acting as a trench around this kingdom. So no one can cross because the Samudras also have a Jantavaha and very difficult to cross at that time. And Ananya Shasanam. So Dilipa Sadrusha Nakopi Shasaka Asi Tasyaha Urvyaha Shasana Anyakopi Shasaka Apinasi. Tadrishim Urvim Dilipaha Shashasa Ityarthaha. हाँ मनोरमा भगिनी प्रश्नः अस्ति वा? हाँ महोदय, वेलावप्रवलयां कर्मधारय समासः. हाँ आगच्छामि. ओके. हाँ इदानीं मया कुत्रापि पुनः एक अर्थः अपि दृष्टः. वेलावप्रवलयां, वलयम् इत्युक्ते यदा मया उक्तं कङ्गनम् अथवा तस्य कटिप्रदेशे यदा किमपि यदा धारणं करोति ते यदा सः तु वसुधाधिपः, वयम् अस्मिन् अग्रिमे श्लोके पश्यामः, वसुधाधिपः, तर्हि पृथिवी तस्य पत्नी इति प्रतिभाति, राज्ञः पत्नी इति प्रतिभाति. इदानीं पश्यतु, यदा तस्य पत्नी अस्ति, तस्य कटिप्रदेशे यथा किमपि अलङ्कारं वेष्टनं कृतमस्ति, तादृशम् उर्वीं सशास इति कवेः कल्पना अपि पश्यन्तु. So just like the entire world or the entire earth was like his wife, who has adorned his waistline with a beautiful ornament from covering all sides, just like a sagara. So sagara was covering the entire kingdom from all sides. Similarly, the sagara and the Samudratatta were protecting his kingdom from all sides, and he was easily able to control, just like he was controlling a single city. Imagine controlling a single city or like a Delhi, and imagine controlling the entire nation like India. How difficult it would be for Narendra Modi to control the entire India, and how easier compared to him to control Delhi. Maybe there are persons who may agree or disagree with me, but it is always easier to control a smaller portion than controlling the whole thing, right? Imagine at that time, we can either say he was controlling the entire Bharat-khanda, which was not divided. At that time, Bharat was extended up to Afghanistan and including Pakistan, and this side, Indonesia, Burma, Sumatra, Java, and the bottom, Sri Lanka. So Ramasya Matu Vimata, Sumitra, was from Sumatra only. So that is why the entire Bharat-khanda was acting as a continuous single Rajyam. Here, Kalidasa Vadati Samagram
पृथिव्याः शासकः अस्ति, परन्तु किञ्चित् इति उत्प्रेक्षा इति वदति, समग्र पृथिवी न भवेत्, किन्तु भारतखण्डः भवितुम् अर्हति इति वयं चिन्तनं कर्तुं शक्नुमः। आदर्श महोदय, भवतः प्रश्नः अस्ति वा? नमः महोदय। महोदय, नमः। वेला इत्युक्ते समय अपि भवति। वेला परन्तु समयः। अस्मिन् सन्दर्भे वेला इत्युक्ते समुद्रतटः, समुद्रतटः अस्तु। अथवा तटम्। अन्य कोऽपि प्रश्नः अस्ति वा? अस्तु, तर्हि सन्धिः एकमेव। महोदय, उर्वीं विशेष्य अस्ति किम् अत्र? न, उर्वीम् इत्युक्ते पृथ्वीं, पृथ्वी का विशेषण 3 है। वेला वप्रवलयाम उर्वीं, परिखीकृत सागराम उर्वीं, अनन्य शासनाम उर्वीं। उर्वीं मतलब पृथ्वी, उसके 3 विशेषण दिए हुए हैं। हाँ, वो विशेष्य है और ये तीनों विशेषण हैं। 3 विशेषण जी। अस्तु, एकमेव अत्र सन्धिः विद्यते, शशास अधिकम् एक वृद्धिसन्धिः भवति। शशासैक अर्थम अन्नपूर्णा भगिनी कृपया पठतु सामान्यार्थः। सम्पूर्ण पृथिव्याः राजा दिलीपः एकः एव आसीत्। समग्रां पृथिवीं सः एकनगरम् इव पालयति स्म। तस्य पुरतः अन्य राजा एव न आसीत्। अखिलायाः पृथिव्याः चक्रवर्ती सः एकः एव आसीत्। उत्तमम्। इदानीं कः पठति? कृष्णप्रिया भगिनी, भावार्थं पठतु कृपया। महोदय, भावार्थः कश्चित् राजा दुर्गप्राकारायुक्तं स्वकीयं लघुराज्यं विना क्लेशं रक्षति, तथा दिलीपचक्रवर्ती द्वन्द्वः अनायासेन एव क्षितीशः सन् शासितवान्। अस्माभिः पूर्वस्मिन् श्लोके दृष्टवन्तः ते रघवः सर्वे, तेषां राज्यं कथम् आसीत्? आसमुद्रक्षितीशानां। प्रथमे एव श्लोकम् अस्माभिः पठितं खलु, समुद्रपर्यन्तं तेषां राज्यम् आसीत्। एते अतः स कविः वदति समुद्रतटानि एव प्राकाराः सन्ति इति वक्तुम् इच्छति। अग्रे पठतु भगिनि। दिलीपस्य राज्ये भूमेः समुद्रतटानि प्राकाररूपाणि क्षम्यतां वेष्टनानि आसन्। दिलीपस्य राज्ये भूमेः सागराः दुर्गरूपेण वेष्टनानि आसन्। दिलीपस्य राज्ये अपरः शासकः न आसीत्। एवं समुद्रपर्यन्तां पृथ्वीं सः दिलीपः एकः एव पालितवान्। अवगन्तुं शक्नुवन्ति वा? सर्वे अवगन्तुं शक्नुवन्ति? महोदय, सम्यक्। आं महोदय। आङ्ग्लभाषायां उषा भगिनी वदतु। आं भ्राता। He governed the earth as if it were a single city, having the shores of the seas for its line of ramparts and the seas themselves for its moats, and owning no other rule. Ruler. Sorry, Tankana dosha. Owning no other ruler. इदानीम् अन्वयार्थः वयं पश्यामः। यानि यानि पदानि अस्माभिः दृष्टानि तेषाम् अन्वयं कुर्मः। अन्वयार्थः सः इत्युक्ते राजा दिलीपः स्वयं। किञ्चित् मया अत्र लिखितमस्ति, the earth is having the shores of the seas for his line of ramparts, wall around the castle, what I've already explained, and the seas themselves for his moats. So deep
trenches around the castle. Now, Vela Vapravalayam. Katham asya padasya vyutpatti bhavati. Velaha samudrakulani, samudratatani, Vapram ityukte barrier, Vrittikayaha bhittihi. So, Durga paritaha स्थिताः वृत्तिः इव उन्नतः वृत्तिकास्तूपः भित्तिः इति वक्तुं शक्नुमः. Valaya, the present now, what I have trying to explain with a lady. So this is the Valaya. Valaya basically is a bangle. The presence of the word Valaya, which usually means a bracelet, in Vela Vapra Valayam suggests a side meaning also. The earth is the spouse of the king who wears a bracelet in the shape of the Vela, a waste zone in the form of the sea, and who is solely obedient to her husband's will. So we will come across, we will discuss the qualities of his wife Sudakshina. Vela Vapravalayam ityukte samudra tataha eva yasyaha prakaraha tadrishim urvim sasashasa. Prakaraha इत्युक्ते एक खातः निखातः ये. So just imagine in the previous time when they were digging up the trench. So what they used to do for the earth, they were removing, right? So someone was digging up, so there is the earth coming up, right? So they were using that earth to make some wall-like structure around the Durga, so that no one can come across this thing. So immediately after the Durga, there is a trench, and after the trench, there is a general bhumi which is outside the protection of the Durga. So in case in the night, they used to take whatever the setuhu or whatever the some sort of big wooden structure they might have constructed to cross. They used to take it over. So now it was very difficult to cross the trench because there is nothing on the top of it so that we can cross it, and no one can swim across because the entire trench was occupied by Jalajantavaha, right? Alligators and whatever big fishes and all. So this way that Durga, the kingdoms at that time were being protected. Okay. Now, so Kavi now is imagining that this is how it was become comparatively easier for him to govern the entire kingdom like a single city, because he doesn't have to worry about who is maybe someone invading his kingdom, because there was no other king as capable of him or capable of Dilipa, and his entire kingdom was protected from all sides by Sagara or by oceans, so no one could cross over. So by the time someone comes, there must be a long time, so the other person or this Dilipa's Sena can easily track down the enemy. Okay, अवगन्तुं शक्नुवन्ति वा सर्वे? प्रश्नः नास्ति? इदानीं परीखीकृतसागराम्. So दुर्गवेष्ट परीखा इत्युक्ते खातः, जलखातः. So दुर्गवेष्टनानि कृताः समुद्राः यस्याः ताम्. So दुर्गस्य परितः यः खातः भवति तादृशं सागराः एव तस्य खातः, तस्याः खातः तादृशीम् उर्वीं ससशास इति अर्थः. Now परीखा इत्युक्ते ditch, दुर्गवेष्टनं, वप्रात् बहिः गभीरः खातः भवति इति परीखाः. परीखीकृतसागरां समुद्रः एव राज्यदुर्गस्य परीखा तादृशीम् उर्वीं ससशास. अन्यशासनां दिलीपात् ऋते अन्यशासकः न आसन् यस्याः तादृशीम् उर्वीं ससशास. हाँ, आदर्श महोदय, प्रश्नः?
महोदय, तो वो परीखी कैसे हो गया वहां पे? अगर परीक्षा शब्द है तो परीखी का प्रयोग कैसे हो रहा है वहां पे? परीखी का मतलब होता है, यहाँ पर मैंने थोड़ी देर पहले बोला है, वो गति समास है। जो अपरीखम परीखी कृत्य, ये जब हम बोलते हैं, जैसे कोई चीज, जैसे कोई घड़ा है, वो व्हाइट नहीं है, उसको हम व्हाइट करेंगे तो क्या हुआ? अशुक्लम शुक्लीकृत्य। उसको जब शुक्लीकृत्य जब लगता है, अशुक्लम शुक्लम कृत्वा, वो गति समास आ जाता है, उसमें च्वी प्रत्यय लगता है। तो वो गति समास के हिसाब से हम लोग जब एक फॉर्म से दूसरे फॉर्म में हम लोग कन्वर्ट करते हैं तो उसको गति समास बोलते हैं। गति एक संज्ञा है जो पाणिनि ने दी है। देयर इज नथिंग टू डू विथ मोशन, इट इज जस्ट अ संज्ञा गिवन बाय पाणिनि। उसमें च्वी प्रत्यय होता है फ्रॉम वन फॉर्म टू अनदर फॉर्म। ओके, सो इसीलिए उसमें परीखी करके ई, या तो ची प्रत्यय है तो ईकार उसमें लगता है। इकार हो या यदि उकार हो तो उकार भी लगता है इसमें। इसीलिए अपरिखम परिखम कृत्वा अथवा परीखी कृत्य। अन्य शासनाम दिलीपेन अन्य शासकाः न आसन् पूर्वीम् इत्युक्ते भूमिं पृथ्वीम् एकपुरीमिव एकनगरम् इव शशास शासितवान् शासनं कृतवान्। इदानीम् अन्वयः कथं भवति चित्रेण माध्यमेन वयं पश्यामः। अस्मिन् श्लोके विद्यमानः तिङन्तं किं? शशास, क्रियापदं शशास इति वयं स्वीकुर्मः। इदानीं प्रश्नानि कानि भवेयुः? एकवारं कोऽपि वदति वा? यदा वयम् अन्वयं कुर्मः तर्हि प्रश्नाः के स्युः? What can be the question we can ask to get the proper anvaya, the meaning of the shloka or whatever we are doing? Anyone can help me with this? कः शशास, कम शशास। Uttamam. Not only this, you can go to anything. I mean, general, you take the word so, and the third vibhakti, kena shashasa. It can be not here, but generally it can be kena. Then प्रश्नार्थक। हाँ, प्रश्न क्या क्या हमारे होने चाहिए अन्वय के लिए? वो तो सप्त ककार जो है उनका भी यूज कर सकते हैं। किम कुत्र कति कदा। हाँ, कुतः कीदृश। हाँ, कुत्र हो गया, और बाद में जब विशेषण को है वो कीदृशः या कीदृशीम या कीदृशम, फिर उसके सब विभक्ति चलेंगे। ठीक है, तो सबसे पहले क्वेश्चन क्या आएगा? हमारे हाथ में आ गया शशास। इदानीं फर्स्ट क्वेश्चन, कः शशास? कः शशास? कर्ता दिलीपः शशास। कां शशास? पूर्वीं शशास। कर्मं पूर्वीं शशास। नाउ द विशेषणानि ऑफ पूर्वीं कीदृशीं पूर्वीं शशास। So there are three विशेषणानि, so we can give वेलावप्रवलयां, परिखीकृत सागरां and अनन्य शासनां पूर्वीं सह शशास। So किमिव शशास. Now there is a upaman द्योतक, so किमिव शशास, एकपुरीं इव शशास. Okay, so this is the shashasa. Pratham is karta, kaha shashasa, then karma, vela vapravalayam, anyan shasanam, parikhikata sagaram, anyan shasanam, urvim, ekapurim iva shashasa. Iti artha. So it becomes easy when you first get all the visheshana and all the kriyapadam and the vibhakti. That's what we are going to do. So this is the akanksha krama. Shashasa, kaha shashasa, saha dilipah shashasa. Kam shashasa, urvim shashasa, prithivim shashasa. Kidrishim urvim shashasa, vela vapravalayam,
परीखीकृत सागराम अनन्य शासनाम पूर्वीम शशास किमिव शशास एक नगरीम इव शशास एक पुरीम इव शशास. So the complete Anvaya will be Saha Velavapravalayam Parikhikrut Sagaram Ananya Shasanam Urvim Ekapurim Iva Prashasa. अवगन्तुं शक्नुवन्ति वा? कोऽपि प्रश्नः नास्ति खलु? इदानीं why we are doing Vakya Vishleshanam and Vibhakti? Just to come to Akanksha Krama and the Anvaya. When we can understand the Kriya Padam and the various Vibhaktis in it, it will be easier for us to question. So Kriya Padam Shashasa. Or if there is no Kriya Padam mentioned, we can take an Adhyahara like Asi, Bhavati, Abhavat, Tadasham. Now Vibhakti. So definitely you all know that depending on the Vibhakti, Saptakakaraha Bhavati. यथा अन्नपूर्णा भगिन्या उक्तम प्रथमा विभक्तौ पदम किमस्ति शशास सह शशास सह इत्युक्ते दिलीपः शशास सो कर्ता आगच्छति काम शशास here we know the linga of the karma padam so we can use kam shasasa. Rather if we don't we can just use an avyaya as kim. So this is also correct, but now that we know that prithivim is a strilingi padam, so we can use kam shashasa. So dvitya vibhaktau kani kadani padani bhaveyuhu. Vela vapravalayam ananya shasanam parikhikrita sagaram urvim ekapurim sasasa. Kimiva iva ityukte avyayam. Now that we can do the akanksha based on this vakya vishleshana and vibhakti. Okay, it will be easier if you do the Vakya Vishleshana and Vibhakti and then do the Anvaya. So we can get what is the Kridanta Padam, what is the Tinganda Padam, what are the Vibhakti and what are the Visheshana used and what is the Visheshya of it. So it can easily be in the same Vibhakti and we can keep it side by side and we can get the Anvaya easily. Now, Vyakaranamshaha Samasaha. Now that each and every padam we are going to analyze. Saha sarve jananti dakarantah sarvanam pullinga tad shabdah prathama ekvachanam. Vela samudra tatah tatam atra akaranta strilinga pada bhavati. Yatohi atra samasta padam asti vela vapravalayam parantu atra akaranta strilingi bhavati. Vapravalayam vapra eva valaya tam. अवधारणा पूर्वक कर्मधारय समास. अवधारणा पूर्वपद कर्मधारय समास. आकारांत स्त्रीलिंग द्वितीय विभक्ति एक वचनम because these are all visheshanam to urvim, so it all in the feminine gender. Parikhikrut sagaram. These are all dvitiya vibhakti. Pashyatu, because urvim is a dvitiya vibhakti. Parikha durgat paritaha khatam ityukte paritaha khanyate iti parikha. So this is the vitpatti of parikha. Paritaha khanyate, digging around it. It's called parikha. Paritaha khanyate iti parikha. Parikhikritaha aparikhaha parikhaha sampadhyamanaha. So just I said it's a gati samasa. Aparikham parikam krutva. So when we are saying krutva, so we have to use dvitiya vibhakti. When you sampadhyamana, it is not a so here it is uses in the first it uses a prathama vibhakti. Aparikhaha parikhaha sampadhyamanaha. Meaning is the same. Which is not dug up has been thought as being dug up specifically for that purpose. Now, parikhikrita sagaram. Parikhikritaha sagaraha yasyaha sa. Parikhikrita sagara tam.
बहुव्रीहि समासः। परीक्षीकृताः सागराः यस्याः सा। So the sagara itself, someone or something whose sagara itself are it's trenched. So parikhīkrutaha sagaraha yasyaha sa. Parikhīkrita sagara tam द्वितीय विभक्ति आकारांत स्त्री द्वितीय एकवचन। अनन्य शासना न अन्य अनन्य नय्य तत्पुरुष समासः। अनन्याः शासनाः यस्याः सा न कोऽपि तस्य शासनं करोति, अन्य शासकः नास्ति तस्याः। न अन्याः अनन्याः शासनाः यस्याः सा तां बहुव्रीहि समासः। आकारांत स्त्री द्वितीय एकवचनम्। पूर्वीं ईकारांत उर्वी शब्द स्त्री द्वितीय एकवचनम्। पृथिवीं शशास शास धातोः कर्तरी लिट् लकार प्रथम पुरुष एकवचन। सामान्य रूपे एतादृश यदा महाकाव्य भवन्ति वा कोऽपि किमपि साहित्यं भवति तर्हि सर्वदा महती तत्र लिट् लकारस्य प्रयोगः एव विद्यमानः भवति। परोक्षे लिट् इति सूत्रेण यथा वयं किमपि न दृष्टवन्तः, यदा तस्य विवरणं वयं कुर्मः तर्हि सामान्य रूपेण लिट् लकारस्य प्रयोगः भवति। We can use, it is not that we can use lit lakara for the very when we are doing our Sambhashana class, we were told that it was maybe about 3,000, 4,000 years before, so we use lit lakara. Not now. Now that we know something which has not been seen by us, but we are describing based on something. So here Kalidasa also is describing this based on Valmiki Ramayana. He has not seen anything in front of his eyes, so he is using lit lakar for everything. Eka purim ekacha puricha tam visheshana purvapada karmadharaya. Eka purim ekacha puricha tam visheshana purvapada karmadharaya. Ikaranta striling dvitiya puri shabda ekvachanam. Iva itikte avyayam. अस्तु अस्मिन् श्लोके मनोरमा भगिनी प्रश्नः। Mode, again, I'm coming back to the Vela Vapravaleyam. You can come to that. So, Vapravalaya, okay, you're saying Avadharana Purvapada, Karmadharya. And how do we connect Vela to that? So, it has been Vela Yasya Vapra, Velaha Eva Valaya Yasya Saha. We can consider that Vela is Samudra Tatani. Samudra Tataha Eva Vapravalaya Tam. So Yeah, we can here you have said Vapra Eva Valaya. So that is Vapravalaya. Now Velaha Eva Vapravalaya. We can kind of Velaha is used as Vapravalaya. Oh, okay. Vela itself is acting as a Vapravalaya. Vapra is ukte Vitti wall and circling. So that is another Avadharana. Yes. Yes. So this is encircling. Something is encircling someone, something. So what is encircling? What is encircling is Vela. Samudra Tatani encircling that kingdom or Urvi. Astu, अन्य कोऽपि प्रश्नः? अस्तु चेत् 31तमः श्लोकं वयं स्वीकुर्मः। तस्य इदानीं तस्य दिलीपस्य पत्न्याः वर्णनम् आरभते। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीदध्वरस्यैव दक्षिणा। पुनः एकवारं। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीदध्वरस्यैव दक्षिणा। का वदति, को वदति वा?
भवानी भगिनी वदतु। तस्य दाक्षिण्यरूढेन वदति महोदय वा? म्यूटम् अस्ति। भगिनी भवानी भगिनी अन्म्यूट् भवतु। क्षम्यतां तस्य दाक्षिण्यरूढेन द्विवारं। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा नाम्ना मगधवंशज तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा तस्य पत्नी दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीत् पत्नी सुदक्षिणेयासीत् त्यासीत् हाँ जी त्यासीत् पत्नी सुदक्षिणेत्यासीत् अस्तु अस्तु पत्नी सुदक्षिणेत्यासीत् अध्वरस्येव दक्षिणा उत्तमं। समग्र श्लोकं पठतु एकवारं। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीत् अध्वरस्येव दक्षिणा। उत्तमं। कृष्णप्रिया भगिनी। आं महोदय। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासी अध्वरस्येव दक्षिणा। उत्तमम् उत्तमम्। अन्नपूर्णा भगिनी पठितुम् इच्छति वा? आं महोदय। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीत् अध्वरस्येव दक्षिणा। उत्तमम्। इदानीं पदच्छेदः करोतु। तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणा सन्धिः अस्ति। अन्य कोऽपि मा वदतु कृपया। भवती जानाति, अहम् अपि जाने। सुदक्षिणा अत्र एकार वर्तते खलु, एकार दृश्यते, तर्हि गुणसन्धिः स्यात्। सुदक्षिणा आकारः पत्नी सुदक्षिणा इति आसीत्। उत्तमम्। अध्वरस्य एव दक्षिणा एव न भवति, इव भवति, तत्र इव भवति, यतोहि अध्वरस्य अकारः भवति अन्तिमे। पत्नी सुदक्षिणा इति आसीत् अध्वरस्य इव दक्षिणा। अत्रापि आसीत् अनन्तरम् अध्वरस्य का सन्धिः? तत्र तो जष्ट्व सन्धि भवति। जष्ट्व सन्धिः। उत्तमम्। तकारस्य। सर्वे अवगन्तुं शक्नुवन्ति वा सन्धयः इतस्मिन् श्लोके? सुदक्षिणा इति गुणसन्धि सुदक्षिणेत्यादि इति अधिकम् आसीत् यणसन्धि इत्यादि अध्वरस्य इव गुणसन्धिः आसीत्। अत्र जष्ट्व मया लिखितव्यम्। अस्तु, अवगन्तुं शक्नुवन्ति वा? अत्र पश्यतु, दिलीपस्य सुदक्षिणा नाम्ना एका पत्नी आसीत्। सा मगधवंशजा, मगधवंशे उत्पन्ना। तस्या गुणाः अनुवर्तिनी सा आसीत्।
दाक्षिण्यम् इति एकः गुणः, औदार्यं यदा वयं वक्तुं शक्नुमः, तस्यां गुणः आसीत् औदार्यम् इति। पुनश्च मल्लिनाथः अपि वदति दाक्षिण्य इत्युक्ते यदा अन्यस्य स्वभाव अनुसार वर्तिनी, तस्याः स्वकीयाः कापि इच्छा नासीत्, पत्युः इच्छानुसारिणी एव सा वर्तनं करोति। अतः दाक्षिण्यरूढेन, दाक्षिण्य पदस्य बहवः अर्थाः भवेयुः। दक्षिणे भवाः यदा तद्धितं कुर्मः तर्हि दक्षिणे जाताः अपि भवति, परन्तु अस्मिन् सन्दर्भे दाक्षिण्यम् इत्युक्ते एकः गुणः अस्ति, यदा दया दाक्षिण्यम् इति वयं वदामः। अतः औदार्यम्, अथवा अस्मिन् यदा मल्लिनाथः वदति एकः अन्यस्याम् अर्थात् पत्युः इच्छानुसारिणी वर्तिनी, तथा यदा दिलीपः यत् इच्छति सा तथैव सा अपि इच्छति इति अर्थः। किमिव सा आसीत्? अध्वरस्य दक्षिणा। अध्वरः इत्युक्ते यज्ञः। यदा यज्ञान्ते वयं दक्षिणां दद्मः खलु ब्राह्मणेभ्यः वा, यथा यावत् पर्यन्तं दक्षिणां वयं न दद्मः तावत् पर्यन्तं यज्ञस्य समाप्तिः न भवति, संपूर्णं न भवति इति अस्माकं शास्त्रः वदति। तावत् अतः, परन्तु अस्माकं शास्त्रानुसारिणे अध्वरः नाम्ना एकः गन्धर्वः अपि अस्ति। तस्या पत्नी अप्सरसः, तस्या नाम अपि दक्षिणा। So by this shloka and by this upma, Kalidasa is connecting two things. One is he is as pavitra as a yajna. Something yajna is definitely pavitra, and because dakshina is as required to fulfill the process of the yajna, so it becomes also pujita, as pavitra as the yajna. Similarly, Dilipaha being a yajna, if we can consider him as a purusha, yajna or gandharva, and sudakshina will be tasya dakshina. So saha namna anuvartini asi, tasya gunanuvartini. तस्य गुणः किम्? औदार्यं, परेच्छायाः अनुसारणं कार्यं सा कर्तुं प्रभवति स्म. What she was doing, for example, if we take in our family, like mothers or our own wife, when she takes care of our family, she doesn't keep her own wishes on top of everyone. She keeps her own wishes at the bottom of everything and thinks what other people in my family wants, and accordingly I will act. So every day she asks what food to be cooked, what should be done. She never tells or anything by cooking herself that I have cooked this food and you have to eat. No, she asks each and everyone that what you want to have, and accordingly she cooks. Similarly, maybe our wife or our mata, as the case may be. So similarly, tasyapi sudakshinaha api tadrisham eva gunaha asit, औदार्यम्. अत्र यतोहि सा पत्नी आसीत्, दिलीपस्य पत्नी आसीत्, पत्युः इच्छानुसारिणी अनुसारवर्तिनी इति, यत् सा पत्युः इच्छा भवति तदेव तस्याः इच्छा अपि भवति. So she was not in opposition with any other person wish, but as going according to her wishes of her husband in his case.
सो दिलीपस्य मनो अनुकूलेन प्रसिद्धा, रूढेन इत्युक्ते प्रसिद्ध, रूढं प्रसिद्धं, प्रसिद्धा मगधवंशे उत्पन्ना, मगधवंशे जाता, मगधवंशजा सुदक्षिणा नाम पत्नी आसीत्। सा यज्ञस्य पत्नी दक्षिणा इव प्रसिद्धा आसीत्। So as Dakshina is important for the yajna, so Sudakshina is also important for Dilipa. As simple as that. Now Bhavartha. Bhuvaneshwari Bhagini कृपया पठतु कृपया भावार्थः। भावार्थः दिलीपस्य भार्या महदवंशोत्पन्ना दक्षिणा तस्याः नाम। सा उदारा भर्तुः चित्तानुवर्तिनी अतः तस्यां दाक्षिण्यगुणः औदार्यम् आसीत्। अतः सा अन्वर्थनामवती, यस्याः नाम तस्याः गुणम् अनुवर्तयति। अन्वर्थनामवती अस्य अर्थः अवगन्तुं शक्नोति वा? यथा नाम तथा गुणम् इति, यथा गुणं तथा नाम। यथा वयं सामान्यरूपे किं पश्यामः, कस्यापि नाम अस्ति विवेकः, पुरुषस्य नाम विवेकः, परन्तु सः सदा दौष्ट्यम् आचरति। तथैव वयं वक्तुं शक्नुमः वा नामानुसारिणी गुणानुसारिणी तस्य नाम न तादृशं, परन्तु सुदक्षिणा तस्य नाम अनुसारवर्तिनी आसीत्। सो जो नाम के अनुसार उसके गुण भी थे, जैसे नाम कोई भी हो लेकिन उसके गुण के हिसाब से वो बनी थी, इसीलिए उसका नाम साक्षात सुदक्षिणा इसीलिए रखा गया, और नाम को वो साक्षात प्रसिद्ध वो हिसाब से उसको प्रसिद्ध भी थी। रूढ़ी मतलब प्रसिद्ध, यहाँ पर जो रूढ़े न प्रसिद्धेव। दिलीपस्य मनो अनुकूलत्वेन, जिसका मन की इच्छा होती है वैसे ही वो उसका आचार होता था। चित्त अनुवर्तिनी, चित्त के हिसाब से उसका वर्तन होता था। चित्तानुवर्तिनी, भर्तुः चित्तानुवर्तिनी, उसके पति के चित्ता जो इच्छा के हिसाब से उसका भी वर्तन होता था। ओके, अवगन्तुं शक्नुवन्ति वा सर्वे? आमां। यया विना सर्वकर्म निष्फलं भवति, तादृशा सर्वस्य पूजिता यज्ञपत्नी इव सुदक्षिणा आसीत्। So as I have said, so unless and until we give dakshina, yajna karyam is not said to be complete. So it is as pious as the yajna itself, because it is said to be the wife of the yajna, so dakshina. So accordingly, Dilipa also was as very pious, and Sudakshina was as pious as the Dakshina. So he was named according to her gunaha. Yatha yajnasya patni Dakshina, तथा एव दिलीपस्य पत्नी सुदक्षिणा अपि प्रसिद्धा आसीत्। अस्तु महोदय, यज्ञस्य पत्नी दक्षिणा किम कारणेन प्रसिद्धा आसीत्? अभी तक तो मैंने यही बताया, यज्ञ जब करते हैं, जो 2-3 मैंने पहले, शायद आपने सुना है नहीं सुना है, मैंने आपको बोला था कि हमारे शास्त्र में लिखा है, जहां तक हम लोग दक्षिणा नहीं देते यज्ञ के बाद, नहीं होता। हाँ, दक्षिणा जब तक देना चाहिए, दक्षिणा जब तक नहीं देते तब तक यज्ञ कार्य कंप्लीट नहीं माना जाता है। तो मानव के शास्त्र में ये भी है कि यज्ञ नाम का कोई गंधर्व है और उसकी पत्नी है वो अप्सरा, वो दक्षिणा नाम की पत्नी है। यहाँ पर ये भी एक भाव है कि दिलीप को उस गंधर्व के साथ में
जोड़ा गया है और सुदक्षिणा को वो अप्सरा के साथ जोड़ा गया है। वो जैसे गंधर्व और अप्सरा है वैसे ही दिलीप और सुदक्षिणा वैसे ही है, ऐसा भाव यहाँ पर व्यतीत किया है। निकुंज जी, ऐसा भी है कि जैसे यज्ञ तभी कंप्लीट होगा जब दक्षिणा हो जाएगी, तो वैसे ही दिलीप भी तभी संपूर्ण होगा जब सुदक्षिणा होगी। हाँ, आप ये सोचिए, कोई भी हमारे धर्म कार्य में बिना पत्नी के कोई कार्य संपन्न नहीं होता। राम ने भी जब अश्वमेध यज्ञ किया था तब सीता नहीं थी, तो उसकी स्वर्ण मूर्ति बना करके उसके पास में बैठाया था और यज्ञ किया था। तो जहां तक पत्नी नहीं होती, इसीलिए उसको पत्नी या धर्म पत्नी कहते हैं, क्योंकि वो उसमें काम आती है यज्ञ में या कोई भी धर्म कार्य में। उसके बगैर काम नहीं होता। धर्म, अर्थ, काम और मोक्ष चारों में हमारे साथ में रहने वाली वो पत्नी हमारी, वो जब तक वो नहीं होती साथ में, तब तक हमारे कोई भी काम संपूर्ण नहीं माने गए हैं। इसीलिए यहाँ पर भी सुदक्षिणा जब तक साथ में नहीं है, वो दिलीप भी कंप्लीट नहीं है, और जैसे यज्ञ की जब तक दक्षिणा नहीं है, वो यज्ञ भी कंप्लीट नहीं माना गया। यही अर्थ है। He had a wife like Dakshina of Yagna, a princess of royal line of Magadha. Sudakshina was Magadha Vamshaja, Magadha Vamshe Utpanna. By name of Sudakshina, a name grown out of her amiability or generosity. So सबके साथ में उसकी उतनी उदारता के हिसाब से उसका नाम दक्षिणा रखा गया था। दाक्षिण्यम, दक्षिणस्य भावः, दक्षिणे भवा, बहुत सारे इसके अर्थ कर सकते हैं, लेकिन यहाँ पर जो अर्थ उचित है वो यही है, वो कि दूसरे की इच्छा अनुसार अपना वर्तन करना, वो इसका अर्थ है। अस्तु, अन्वयार्थः, जो एक एक पद है उसका अर्थ हम लोग देखेंगे। तस्य राज्ञः दिलीपस्य, मगध वंशजा, मगध वंशे जाता अथवा मगध कुले उत्पन्ना, कुले हो गया है रूढ़ेन। पुनः निकुंज जी, थोड़ा स्पेलिंग मिस्टेक है उधर एक, मगध में मगध कुले की जगह कुले होना चाहिए। अच्छा, ओके, दीर्घ उकार हो गया ना। धन्यवाद। दाक्षिण्य रूढ़ेन, यहां जिन्हें में से कहा कि ये मल्लिनाथ ने ये व्याख्या की है, परच्छन्दानुवर्तनम, स्वस्याः मनोरथानां त्यागम करोति स्म, अपनी इच्छा का त्याग उसने किया और केवल पति की इच्छा अनुसार वो कार्य करती थी। स्वस्यायाः इच्छायाः त्यागम, छंदः अस्मिन् अर्थे आशयः, इंटेंशन। So what his husband intention is, she was acting according to her husband's wishes or intentions. Para chanda anuvartanam, para chanda anuvartanam, समस्त पदम अस्ति, तो छंदः यहाँ पर उसका अर्थ होता है आशयः, intention, not the छंदस as we are taking. इति दाक्षिण्यम तेन, सो तृतीया विभक्ति, तेन रूढ़ेन, रूढ़ इत्युक्ते प्रसिद्धः, भर्तुः चित्तानुवर्तनम दाक्षिण्यम, ये भी उसका अर्थ किया गया है। पति की इच्छा अनुसार उसका वर्तन होता था। नामना अभिधानेन, उसका नाम था सुदक्षिणा का, इसीलिए। अतः अन्वर्था नामवती, जैसा उसका अर्थ है वैसा ही उसका नाम है। अध्वरस्य यज्ञस्य, दक्षिणा इव एतन नामनी, जैसे दक्षिणा के नाम जैसी वो दक्षिणा है, वो यज्ञ पत्नी है, वो भी पूजिता है, सर्वस्य पूजिता, यया विना यज्ञ सर्वकर्म निष्फलौ भवति। पत्नी भार्या कलत्रम आसीत बभूव अवर्तत। ठीक है, ये हम लोग पद के सभी अर्थ देखें। नाउ वाक्य विश्लेषण विभक्ति ही, क्रियापदम
आसीत्। प्रथमा विभक्तौ पत्नी मगधवंशजा सुदक्षिणा दक्षिणा, बिकॉज सुदक्षिणा और दक्षिणा वो कर्ता है और पत्नी और मगध वंशजा आप जैसे विशेषण ले लीजिए तो वो भी प्रथमा विभक्ति में आएगी। तृतीया दाक्षिण्य रूढ़ेन और नामना, नामन शब्द है उसकी तृतीया नामना। षष्ठी तस्य अध्वरस्य, अध्वर का मतलब होता है अध्वान राति इति अध्वरः। अध्वान जो होता है वो स्वर्ग प्रति जो मार्ग जो जाता है वो ददाति, राति इत्युक्ते ददाति, अध्वान राति इति अध्वरः। स्वर्ग तक जाने का मार्ग जो देता है वो अध्वरः। यज्ञ से स्वर्ग के मार्ग तक जाने की प्रशस्ति होती है, इसीलिए अध्वरः ये नामकरण हुआ। अध्वान राति इति अध्वरः, राति इत्युक्ते ददाति, अध्वान इत्युक्ते स्वर्गमार्गम्। अस्तु, षष्ठी तस्य अध्वरस्य इव इति अव्यये सन्ति। आकांक्षाक्रमः वयं पश्यामः। आसीत्, का आसीत्? पत्नी आसीत्। कस्य पत्नी आसीत्? तस्य पत्नी आसीत्। नाउ पत्नेः विशेषणानि कानि? कादृशीं पत्नीम् आसीत्? मगधवंशजा। इदानीं दाक्षिण्यरूढेन नाम्ना सुदक्षिणा इति अध्वरस्य दक्षिणा इव पत्नी आसीत्। So we can accordingly we can mix up tasya. Now second, tasya मगधवंशजा दाक्षिण्यरूढेन नाम्ना, sorry, मगधवंशजा दाक्षिण्यरूढेन सुदक्षिणा इति नाम्ना पत्नी अध्वरस्य दक्षिणा इव आसीत्। तस्य मगधवंशजा, मगधवंशजा ये भी सुदक्षिणा का विशेषण है। दाक्षिण्यरूढेन नाम्ना सुदक्षिणा इति अध्वरस्य दक्षिणा इव आसीत्। ठीक है, ये हम लोग आकांक्षा क्रम है यहां पर देखेंगे। आसीत्, का आसीत्? पत्नी आसीत्। कस्य पत्नी? तस्य दिलीपस्य। कीदृशी सा? मगधवंशजा, मगधवंशे जाता। केन नाम्ना रूढ़ा अथवा प्रसिद्धा? सुदक्षिणा इति दाक्षिण्यरूढेन रूढ़ा प्रसिद्धा। का इव आसीत्? अध्वरस्य दक्षिणा इव आसीत्। सो इन शॉर्ट, आसीत् क्रियापदम, का आसीत्? पत्नी आसीत्। कस्य पत्नी? इदानीं सम्बन्धः, तस्य दिलीपस्य। सा कीदृशी? मगधवंशजा। विशेषण, केन नाम्ना रूढ़ा? सो केन नाम्ना प्रसिद्धा? सुदक्षिणा इति नाम्ना प्रसिद्धा। दाक्षिण्यरूढेन प्रसिद्धा इति। का इव? स अध्वरस्य दक्षिणा इव आसीत् इति अर्थः। अन्वयः अस्माभिः दृष्टः। अध्वरस्य दक्षिणा इव मगधवंशजा दाक्षिण्यरूढेन सुदक्षिणा इति नाम्ना तस्य पत्नी आसीत्। सो जस्ट लाइक अध्वरस्य वाइफ दक्षिणा, Sudakshina being a Magadha Vamshaja, he was named according to her guna, Dakshinyam. He was famed or named according to her gunam. Tasya Patni Asi was her wife. Okay, एतावत् पर्यन्तं संशयः अस्ति वा? तर्हि व्याकरणंशाः समासश्च। तस्य दकारान्तः तद् शब्द पुल्लिंग षष्ठी एकवचनं। दाक्षिण्यं, दक्षिणस्य भावः तद्धितवृत्तिः तत्र भी भवति।
दाक्षिण्येन रूढ़म, दाक्षिण्य रूढ़म तृतीया तत्पुरुष समासः। सो नामना नकारांत नपुंसकलिंग नामन शब्द तृतीया विभक्ति एक वचन। मगध वंशजा, मगधाना वंश, मगध वंश, तस्मिन् जाता मगध वंशजा। So this is an upabada samasa and krutabuddhi. So the person know the samasa and vrittihi, they can understand. So where you are find some sort of a verb, generally in samasa it happens only between namapadam. So it cannot happen between a kriyapadam and a namapadam. But in some cases, kriyapadam being converted by a krudanta, here jan iti dhatu asti, janayati, tasya krudanta bhavati jatah अथवा जाता तथा प्रत्यांत शब्द। सो तस्य कृदंत भवति जन जाता, मगधानां वंशे जाता, उपपद समास। सो फर्स्ट कृदंत एंड देन इट इज अ उपपद समास। पत्नी ईकारांत स्त्रीलिंग प्रथमा एकवचनम, सुदक्षिणा आकारांत स्त्री प्रथमा एकवचनम, इति इव अव्यये आसीत् अस् भूमि धातोः लंग लकार कर्तरि प्रथम पुरुष एकवचनम परस्मैपदी। अध्वरस्य उकारांत पुल्लिंग षष्ठी एकवचनम, अध्वरः इत्युक्ते अध्वानं स्वर्गमार्गं राति ददाति इति, अध्वानं राति इति अध्वरः। दक्षिणा आकारांत स्त्री प्रथमा एकवचनम्। अस्तु, श्लोकद्वयम् अस्माभिः समाप्तम्। कोऽपि सन्देहः अस्ति चेत् प्रष्टव्यः। तृतीयं श्लोकं कर्तुम् इच्छति वा समयः समाप्तः भवति? यदा कर्तुम् इच्छति चेत् कारयामि, अन्यथा समापयामः। समापयतु भवान्। I was expecting the same question. भोजनमपि करणीयं खलु। धन्यवादः।